ॐ नमो भगवते वासुदेवाय। अध पञ्चमोऽध्यायः। ऋषय ऊचुः सूदास्माकं मनः कामं मग्नं संशयसागरे यक्तोऽथं महस्ताश्चर्यं जगद्विस्मयकारकं यन्मूर्धा माधवस्याभि गदो देहात् पुनः परं हयग्रीवस्तदो जातः सर्वकर्ता जनार्दनः वेदोऽपि स्तौतियं नित्यं देवा सर्वे यदाश्रयाः आदिदेवो जगन्नाथः सर्वकारणकारणः तस्याभिवदनं छिन्नं देवयोगात् कथं तदा तत्सर्वं कथयाशु त्वं विस्तरेण महामते। सूत उवाच शृण्वन्तु मुनयः सर्वे सावधाना समन्ददः चरितं देवदेवस्य विष्णोर्परमतेजसः कदाचिद्दारुणं युद्धं कृत्वा देव सनातनः दशवर्षसहस्राणि परिश्रान्तो जनार्दनः समे देशे शुभे स्थाने कृत्वा पद्मासनं विभुः अवलम्ब्य धनुत्सज्यं कण्डदेशे धरास्थितं दत्त्वा भारं धनुष्कोड्यां निद्रामापरमापतिः श्रान्तत्वा दैवयोगा च जातस्तत्रातिनिद्रदः तदा कालेन कियदा देवा सर्वे सवासवाः ब्रह्मेशः सहिता सर्वे यज्ञं कर्तुं समुद्यताः गदा सर्वेद वैकुण्ठं द्रष्टुं देवं जनार्दनं देवकार्यार्थसिद्ध्यर्थं मखानामभिदं प्रभुम् अदृष्ट्वा तु तदा तत्र ज्ञानदृष्ट्या विलोक्यते यत्रास्ते भगवान् विष्णुः जग्मुस्तत्रस्तदाधुधा ददृश्युस्ते तदेशानं योगनिद्रावशं गतं विचेतनं विभुं विष्णुं तत्रासां चक्रिरे सुरा स्थितेषु सर्वदेवेषु निद्रासुप्ते जगत्पदौ चिन्तामाभुसुरा सर्वे ब्रह्मरुद्रपुरोगमाः तानुवाजत्तदशक्र किं कर्तव्यं सुरोतमाः निद्राभङ्गः कथं कार्य चिन्तयन्तुः सुरोतमाः तमुवाजत्तदा शाभुर्निद्राभङ्गेऽस्ति भूषणं कार्यं चैव प्रकर्तव्यं यज्ञस्य सुरसत्तमाः उत्पादिता तदा वम्री ब्रह्मणा परमेष्टिना तया भक्षयितुं तत्र धनुषोग्रं धरास्थितं भक्षितेऽग्रे तदा निक्मं गमिष्यति शरासनं तदा निद्राविमुक्तोऽसौ देवदेवो भविष्यति देवकार्यं तदा सर्वं भविष्यति न संशयः स वम्रीं सन्धिदेशाथ देवदेव सनातनः तमुवाजत्तदा वम्री देवदेवस्य मापतेः निद्राभङ्गः कथं कार्यो देवस्य च गदां गुरोः निद्राभङ्गः कदा छेदो दम्पत्यो प्रीतिभेदनं शिशुमातृविभेदश्च ब्रह्महत्या समं स्मृतम् तत्कथं देवदेवस्य करोमि सुखनाशनं किं फलं भक्षणादेव येन पापं करोम्यहं सर्वस्वार्थवशोकलोक कुरुते पादकं किल तस्मादहं करिष्यामि स्वार्थमेव प्रभक्षिणम् ब्रह्मोवाच तव भागं करिष्यामो मगमध्ये यदा शृणु तेन त्वं कुरु कार्यं नो विष्णुं बोधयमाचिरम् होमकर्मणि पार्श्वे च हविर्दानात् पतिष्यति तत्ते भागं विजानीहि कुरु कार्यं त्वरान्विता सूत उवाच इत्युक्ता ब्रह्मणा वम्री धनुषोग्रं त्वरान्विता चखादः संस्थितं भूमौ विमुक्ता ज्ञातदाभवत् प्रत्यञ्जायं विमुक्तायां मुक्ता कोटिस्तदोतरा शब्दः समभवत् घोरः तेन स्तरस्तासुरास्तदा ब्रह्माण्डं क्षुभिदं सर्वं वसुधा कविता तदा समुद्राश्च समुद्विग्नाः त्रेषुश्च जलजन्दवः वपुर्वातास्तदा चोग्राः पर्वताश्च गम्भीरे उल्कापादा महोत्पादा बभ्रुवुर्दुःखशांसिनः दिशो घोरत्तराश्चारन् सूर्यो पुंप्यंस्तु दगदो भवत् चिन्तामाभुसुरा सर्वे किं भविष्यति दुर्दिने एवं चिन्तयतां तेषां मूर्धद्विष्णो सकुण्डलः गदः समुकुडक्वाभि देवदेवस्य तापसाः अन्धकारे तदा घोरे शान्ते ब्रह्महरौ तदा शिरोहीनं शरीरं तु ददृशा देवि लक्षणं दृष्ट्वा कबन्धं विष्णोस्ते विस्मितासुरसत्तमाः
चिन्दासागमनाश्ना च रुरुदोषोककर्षिताः हानाद किं प्रभो जातम् अत्यद्भुतममानुषं वैशसं सर्वदेवानां देवदेव सनातन मायेयं कस्य देवस्य यया तेद्य शिरोहृतम् अच्छेद्यस्त्वम् अभेद्योऽसि अप्रदाह्योऽसि सर्वदा एवं गदे त्वयि विभो मरिष्यन्ति च देवताः कीदृशस्त्वयि न स्नेहः स्वार्थेनैव रुदामहे नायं विघ्नकृतो दैत्यः न यक्षैर्न च राक्षसैः देवैरेव कृतः कस्य भूषणं चर्रमापते परादीनासुरा सर्वे किं कुर्मः क्व वज्राम च शरणं नैव देवेश सुराणां मूढचेतसां न चैषा स्वात्विकी माया राजसी न च तामसी यया छिन्नं शिरस्तेद्य मायेशस्य जगद्गुरोः क्रन्दमानान् तदा दृष्ट्वा देवान् शिवपुरोगमान् बृहस्पतिस्तदोवाच शमयन् वेदवित्तमः रुदितेन महाभागाः क्रन्दितेन कदापि किम् उभायश्चात्र कर्तव्यः सर्वदा बुद्धिगोचरः दैवं पुरुषकारश्च देवेशः सदृशा बुभौ उभायश्च विधातव्यो देवात् फलति सर्वदा इन्द्र उवाच देवमेव परं मन्ये दिक्पौरुषम् अनर्थकं विष्णोरभिशिरच्छिन्नं सुराणां चैव पश्यतां ब्रह्मोवाच अवश्यमेव भोक्तव्यं कालेनापादितं च यत् शुभं वाप्यशुभं वापि दैवं कोऽधिक्रमेत् पुनः देहवान् सुखदुःखानां भोक्ता नैवात्र संशयः यदा कालवशात् कृतं शिरो मे शम्भुना पुरा तदैव लिङ्गपादश्च महादेवस्य शापतः तदैवाद्य हरेर्मूर्धा पतितो लवणाम्बसी सहस्रभगसम्प्राप्तेर्दुःखं चैव शचीतपतेः स्वर्गाद्भ्रंशस्तदा वासः कमले मानसे सरे एते दुःखस्य भोक्तारः केन दुःखं न भुज्यते संसारेऽस्मिन् महाभागाः तस्माच्चोगं त्यजन्तु वै चिन्तयन्तु महामायां विद्यादेवीं सनातनीं सा विधास्यति न कार्यं निर्गुणा प्रकृतिः परा ब्रह्मविद्यां जगद्धात्रीं सर्वेषां जननीं तदा यया सर्वमिदं व्याप्तं त्रैलोक्यं सचराचरं सूत उवाच इत्युक्त्वा वैसुरान् वेधा निगमानन्निदेशः देहयुक्तान् स्थानस्तिनाग्रे सुरः कार्यार्थसिद्धये ब्रह्मोवाच स्तुवन्तु परमां देवीं ब्रह्मविद्यां सनातनीं गुडागीं च महामायां सर्वकार्यार्थसाधनीं तच्छ्रुत्वा वचनं तस्य वेदा सर्वाङ्गसुन्दराः तुष्टभुर्ज्ञानगम्यं ता महामायां जगत्स्थितां वेदा ऊचुः नमो देवी महामाये विश्वोत्पत्तिरगे शिवे निर्गुणे सर्वभूतेषि मातः शङ्करकामदे त्वं भूमि सर्वभूतानां प्राणप्राणपदां तदा धीश्रीकान्ति क्षमा शान्तिः श्रद्धा मेधा धृतिः स्मृतिः त्वमुद्गीतेऽर्थमात्रयसि गायत्री व्याहृतिस्तदा जया च विजया धात्री लज्जा कीर्तिस्पृहा दया त्वां संस्तुमो बभुवनत्रयत् संविधान दक्षां दयार सुरसयुतां जननीं जनानां विद्यां शिवां सकललोकहितां वरेण्यां वाग्बीजवासनिपुणां भवनाशकर्त्रीं ब्रह्माहरः शौरिसहस्रनेत्र वाग्वह्नि सूर्या भुवनादिनादाः ते त्वत्कृता सन्ति ततो न मुख्याः मादायदस्त्वं शिरजङ्गमानां सकलभुवनमेतत्कर्तुकामा यदा त्वं सृजति जननी देवान् विष्णुरुद्रा च मुख्यान् स्थितलयन जननं तैकारयस्येकरूपा न खलु तव कदन्ति देवि संसारलेशा न ते रूपं वेत्तुं सकलभुवने कोऽपि निपुणो न नाम्नां सख्याते कदिरुमिह योग्योऽस्ति पुरुषः यत्तल्पं किलालं कलयितुमशक्तः स तु नरः कदं पारावारा कलन चतुरस्यादृतमदिः न देवानां मध्ये भगवति तवानन्दविभवं विजानात्येव
गोपी त्वमिकद्भुवनैकासि सदनी कथं विद्या विश्वं सकलमभिचैकारचयसि प्रमाणं त्वेतस्मिन् निगमनवचनं देवि विहितं निरीहैवासि त्वं निखिलजगतां कारणमहो चित्रं ते चित्रं भगवति मनो नो व्यधयति कथं कारं वाच सकलनिगमानो चरणगुण प्रभावस्वं यस्मात् स्वयमभिजानासि परमं न किं जानासि त्वं जननी मधुजिमौर्लिपतनं शिवे किं वा ज्ञात्वा विविदशसि शक्तिं मधुजिदः हरे किं वा मादर्दुरिददरिशा बलवती भवत्या पादाब्जे भजन निपुणे क्वास्ति दुरिदम् उपेक्षा कायेच्छेयं तव सुरसमुखेति विषमा हरेर्मुद्रो नाशो मदमिकमहाश्चर्यजनकं महद्दुःखं मादस्त्वमसि जनन चेदकुशला न जानीमो मौलिर्विडगविलम्बकदबभूद् ज्ञात्वा दोषं सकलसुरवादिदं देवचित्ते किं वा विष्णावमरजनिदं दुष्कृतं पादिदं ते विष्णोर्वा किं समरजनिदकोपवर्गोति वेगात् चेतुं मादस्तव विलसितं नैव विद्मोत्रभावं किं वो दैत्यै समरविजितै तीर्थै देशस्सुरम्ये घोरं तप्त्वा भगवती वरं लब्धद्वद्भिर्भवत्याम् अन्तर्धानं गमिदमधुना विष्णुशीर्षं भवानी द्रष्टुं किं वा विगतशिरसं वासुदेवं विनोदः सिन्धुपुत्रारोषिदा किं त्वमाद्ये कस्मिदेनां प्रशसेनादहीनां क्षन्तव्यस्तश्वां सजादापराधो बुद्ध्याप्यैनं मोदिदां तां कुरुष्व एते सुरास्त्वां सततं नमन्ति कार्येषु मुख्या प्रदितप्रभावाः शोगार्णवातारय देवि देवान् उद्धाप्य देवं सकलनाधिनाथं मूर्धागतक्वाम्ब हरेर्न विद्मो नान्योऽस्त्युपाल पाय खलु जीवनेद्य यथा सुधा जीवन कर्म दक्षा तदा जगज्जीविदासि देवी सूत उवाच एवं स्तुता तदा देवी गुणातीता महेश्वरी प्रसन्ना परमा माया वेदैः साङ्गैश्च सामगैः तानुवाचत्तदा वाणी चाकाशस्ता शरीरिणी देवान् प्रति सुखैः शब्दैः जनानन्दकरी शुभा मा कुरुध्वं सुराश्चिन्दां स्वस्थातिष्ठन्तु चामराः स्तुताहं निगमैकामं सन्तुष्टास्मि न संशयः यः पुमान् मानुषे लोके स्तौत्येतां कामकीं स्तुतिं पठिष्यति सदा भक्त्या सर्वान् कामानवाप्नुयात् शृणोति वा स्तोत्रमिदं मदीयं भक्त्या त्रिलोक्यं तददं नरो नयः विमुक्तदुःखः स भवेत् सुखी च वेदोक्तमेदन्ननु वेदतुल्यं शृण्वन्तु कारणं चाद्य यद्गतं वदनं हरेः अकारणं कथं कार्यं संसारेऽत्र भविष्यति उददेस्तनयां विष्णुः संस्थितामन्तिके प्रियां जखासवदनं वीक्ष्य तस्यास्तत्र मनोरमं तया ज्ञातं हरिर्नूनं कथं मां हसति प्रभुः विरूपं हरिणा दृष्टं मुखं मे केन केतुना विना विकारणेनाद्य कथं हासस्य सम्भवः सप्तनीव कृता तेन मन्येन्यावरवर्णिनीं ततः कोपयुधा जाता महालक्ष्मी तमो गुणा तामसी तु तदा शक्तिः सदस्या देहे समाविशत् केनचित् कालयोगेन देवकार्यार्थसिद्धये प्रविष्टा तामसी शक्तस्तस्या देहे दिदारुणां तामस्याविष्टदेहा सा चुगोपादिशयं तदा शनकैः समुवाचेदम् इदं पदतु ते शिरः स्त्रीस्वभावाच्च भावित्वात् कालयोगात् विनिर्गतः अविचार्यत्तदा दत्तः शापस्वसुखनाशनः सपत्नी सम्भवं दुःखं वैदव्यादधिगं त्वदि विचिन्त्य मनस्तेत्युक्तं तामसी शक्तियोगदः अनृतं साहसं माया मूर्खत्वम् अधिलोभता असौचं निर्दयत्वं च स्त्रीणां दोषा स्वभावजाः सशीर्षं वासुदेवं तं करोम्यद्य यदा पुरा शिरोस्य शापयोगेन निमग्नं लवणाम्बुधौ अन्यच्च कारणं किञ्चित् वर्तते सुरसत्तमाः भवतां च महत्कार्यं भविष्यति न संशयः पुरा दैत्यो महाबाहुर्हयग्रीवेति विश्रुतः तपश्चक्रे सरस्वत्यात् तीरे परमदारुणं
जपन्नेकाक्षरं मन्त्रं मायाबीजात्मकं मम निराहारोजिदात्मा च सर्वभोगविवर्जितः ध्यायन् मां तामसीं शक्तिं सर्वभूषणभूषिताम् एवं वर्षसहस्रं च तपश्चक्रेदि दारुणं दशाखं तामसं रूपं कृत्वा तत्र समागता दर्शने पुरतस्तस्य ध्यातं तत्तनेन यादृशं सिंहोपरि स्थिता तत्र तमभोजं दयान्विदा वरं ब्रूहि महाभाग ददामि तव सुव्रताम् इति श्रुत्वा वजो देव्या दानवप्रेमपूरितः प्रदक्षिणां प्रणामं च चकारत्वरितस्तदा दृष्ट्वा रूपं मदीयं स प्रेमोर्मफुल्लविलोचनः हर्षाश्रुपूर्ण यत्स्तुष्टाव च मां तदा हयग्रीव उवाच नमो देव्यै महामाये सृष्टिस्थित्यन्धकारिणि भक्तानुग्रहचतुरे कामदे मोक्षदे शिवे दरां भुजे च पवन खपञ्जानां च कारणं त्वं गन्धरसरूपाणां कारणं स्पर्शशब्दयोः घ्राणां च रसना चक्षुः त्वच्छ्रोत्रमिन्द्रियाणि च कर्मेन्द्रियाणि चान्यानि त्वत्तः सर्वं महेश्वरी श्रीदेव्युवाच किं तेऽभीष्टं वरं ब्रूहि वाञ्छितं यद्ददामि तत् परितुष्टास्मि भक्त्या ते तपःसा चाद्भूतेन च हयग्रीव उवाच यदा मे मरणं मा तन्न भवेत् तथा गुरु भवेयम् अमरो योगी तदा जेयः सुरासुरैः श्रीदेव्युर्वाच जातस्य हि ध्रुवं मृत्युर्ध्रुवं जन्म मृतस्य च मर्यादा चेद्यसि लोके भवे च कथमन्यदाम् एवं त्वं निश्चयं कृत्वा मरणे राक्षसोत्तमा वरं वरय चेष्टं ते विचार्य मनसा किल हयग्रीव उवाच हयग्रीवाच मे मृत्युर्नान्यस्मा जगन्तव्ये इति मे वाञ्छितं कामं पूरयस्व मनोगतं श्रीदेव्युर्वाच गृहां गच्छ महाभाग कुरुं राजं यदा सुगं हयग्रीवाधृते मित्रुर्न ते दूरं भविष्यति इति दत्त्वा वरं तस्मा अन्तर्धानं गदा तदा मुदं परमिगां प्राप्य सोऽपि स्वभवनं गदः स पीडयदि दुष्टात्मा मुनीन् वादांश सर्वशः न कोऽपि विद्यते तस्य हन्ताद्य भुवनत्रये तस्माच्शीर्षं हयस्यास्य समुद्यत्य मनोहरं देहेऽत्र विशिकुरो विष्णोस्त्वष्टा संयोजयिष्यति हयग्रीवोद भगवान् हनिष्यति तमासुरं पाविष्टं दानवं क्रूरं देवनां हितकाम्यया सूत उवाच एवं सुरांस्तदा भाष्य शर्वाणि वीररामः देवास्तदादिसन्तुष्टा तमूर्च्छोर्देवशिल्पिनं देवा ऊचुः कुरु कार्यं सुराणां वै विष्णोर्शीर्षाभियोजनं दानवप्रवरं दैत्यं हयग्रीवो हनिष्यति सूत उवाच इति श्रुत्वा वजस्तेषां त्वष्टा चातितत्वारमिदः वाजिशीर्षं च कर्ताशु खड्गेन सुरसन्निधौ विष्णुशरीरे तेनाशु योजितं वाजिमस्तशं हयग्रीवो हरिर्जादो महामाया प्रसाददः क्रियदा तेन कालेन दानवो मददर्पितः निहतस्तरसा सङ्ख्ये देवानां रिपुरोजसां य इदं शुभमाख्यानं शृण्वन्तु भुवि मानवाः सर्वदुःखविनिर्मुक्तास्ते ते भवन्ति न संशयः महामाया चरित्रं च पवित्रं पावनाशनं फडदां शृण्वदां चैव सर्वसम्पत्तिकारकम् इति श्रीदेवी भागवते प्रथमस्कन्धे पञ्चमोऽध्यायः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द थैंक यू।